ॐ अस्य श्री पंचमुख हनुमत् मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता क्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रैं अस्त्राय फट् इति दिग्बन्धः श्रीगरुड उवाच अध ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकाम्यार्थसिद्धिदं पूर्वान्तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकराळवदनं भ्रुकुटीकुटिलेक्षणं हसैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अच्युग्रतेजोवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं धानवातं करं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासूरं जघानशरणं तत्स्या सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखरुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खड्वांगं पाशमंकुशपर्वतं मुष्टिं कौमदिकीं वक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्पुनिपुङ्गवं एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनो विपिष्टं तं सर्वाभरणभूषितं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखिरं कपिराजवर्यं पीताम्बरादिमुकुटैरुपशोभिताङ्गं पिङ्गाक्षमाद्यमिनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुं संहार मां रक्ष श्रीमन्नापादमुद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनादाय स्वाहा ॐ नमो भगवते पञ्चवदनाय
पश्चिम मुखाय गरुडाननाय सकल विषहराय स्वाहा। ओम नमो भगवते पंचवदनाय उत्तर मुखाय आदिवराहाय सकल संपत्कराय स्वाहा। ओम नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशंकराय स्वाहा। ॐ मत्स्य श्री पंचमुख हनुमत् मंत्रस्य श्री रामचंद्र ऋषिः अनुष्टुप् छन्दः पंचमुख वीर हनुमान देवता हनुमान इति बीजं वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकं श्रीरामदूत हनुमत्प्रसाद सिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिकं विन्यसेत्। ॐ अञ्जनीसुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पंचमुख हनुमते करतलकरपृष्ठाभ्यां नमः इति करन्यासः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय औषट्। ॐ पंचमुख हनुमते अस्त्राय फट्। पंचमुख हनुमते स्वाहा इति दिग्बन्धः अध ज्ञानम्। वंदे वानर नारसिंह खगराट प्रोडाश्वपत्रान्वितं दिव्यालंकरणं त्रिपंचनयनं देदीप्यमानं रुचा। हस्तैर्जैरसिखेट पुस्तकसुधां कुंभां कुशात्रिंहलं खड्वांगं पणिभूरुहं दशभुजं सर्वारि वीरापहं। अध मंत्रः। ॐ श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीता दुःख निवारणाय लंकादहनकारणाय महाबल प्रचंडाय फल्गुन सखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्र निर्लंघनाय पिंगल नयनाय मित विक्रमाय सूर्यबिंब फल सेवनाय दुष्ट निवारणाय दृष्टि निरालंकृताय संजीविनी संजीवितांगद लक्ष्मण महाकपि सैन्य प्राणदाय दशकंठ विद्वंसनाय रामेष्टाय महाफाल्गुन सखाय सीता सहित राम वरप्रदाय षट्प्रयोगाम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरि मर्कट मर्कटाय
बम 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 औषध स्वाहा ओम हरि मर्कट मर्कटाय पम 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 पट स्वाहा ओम हरि मर्कट मर्कटाय खेम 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 मारणाय स्वाहा ॐ हरि मर्कट मर्कटाय लुं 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 आकर्षित सकल संपत्कराय स्वाहा ॐ हरि मर्कट मर्कटाय धं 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 शत्रुसंहनाय स्वाहा ॐ तं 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 कूर्ममूर्तये पञ्चमुखवीर हनुमते परयन्त्र परतन्त्रोच्चाटनाय स्वाहा ॐ खं खं गं घं जं चं छं जं झं ञं ठं ठं दं धं नं तं धं दं धं नं पं पं बं धं मं यं रं लं वं शं शं सं हं लं क्षं स्वाहा इति दिग्बन्धः ॐ पूर्वकपिमुखाय पञ्चमुखहनुमते तं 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 सकलशत्रुसंहारणाय स्वाहा ॐ दक्षिणमुखाय पञ्चमुखहनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सकलभूतप्रेतदमनाय स्वाहा ॐ पश्चिममुखाय गरुडाननाय पञ्चमुखहनुमते मं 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 सकलविषहराय स्वाहा ॐ उत्तरमुखाय आदिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुखहनुमते स्वाहा ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजन निर्वाहकाय स्वाहा ॐ मञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीरहनुमते स्वाहा भूतप्रेतपिशाच ब्रह्मराक्षसशाकिनी ढाकिन्यन्त ऋक्षग्रहपरयन्त्रपरतन्त्रोच्छटनाय स्वाहा सकलप्रयोजननिर्वाहकाय पञ्चमुखवीरहनुमते श्रीरामचन्द्रवरप्रसादाय जं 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 स्वाहा इदं कवचं पठित्वा तु महाकवचं पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं
द्विवारं तु पठे नित्यं पुत्र पौत्र प्रवर्धनम् त्रिवारं च पठे नित्यं सर्वसंपत्करं शुभम् चतुर्वारं पठे नित्यं सर्वरोगनिवारणम् पञ्चवारं पठे नित्यं सर्वलोकवशंकरं षड्वारं च पठे नित्यं सर्वदेवशंकरं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्य मिष्टकाम्यार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् निर्बलो रोगयुक्तश्च महाव्याधादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात् इति सुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुखहनुमत्कवचं संपूर्णं।